प्रधानमंत्री नरेंद्र मोदी अद्य दिल्ल्यां भारतमण्डपम् इत्यत्र ऐषमः इंडिया मोबाइल कांग्रेस इत्यस्य सप्तमसंस्करणस्य कुर्यात् उद्घाटनम्। देशे शैक्षणिकसंस्थानेभ्यः शतसंख्याकाः 5G यूज केस लैब्स इति प्रयोगशालाः अपि प्रदास्यति। एताः प्रयोगशालाः 100 5G लैब्स प्रहल इत्यन्तर्गतं विकसिताः क्रियन्ते। मध्यप्रदेशस्य चित्रकूटस्थले अद्य प्रधानमंत्री नरेंद्र मोदी सद्गुरु सेवा संघन्यासस्य प्रथमाध्यक्षस्य स्वर्गीयस्य अरविंद भाई मफतलाल इत्यस्य शताब्दी वर्षकार्यक्रमे भवेत् सम्मिलितः। न्यासद्वारा स्थापितस्य चिकित्सालयस्य नूतन परिसरस्य कुर्यात् उद्घाटनं। सहैव तुलसी पीठन्यासे जगद्गुरु रामभद्राचार्येण लिखितानां पुस्तकानां विदध्यात् विमोचनम्। केंद्रीय गृहमंत्री अमित शाह अद्य तेलंगाना प्रवासे। सरदार वल्लभभाई पटेल राष्ट्रीय आरक्षि सेवा अकादम्यां भारतीय आरक्षि सेवायां परिवीक्षाधीनानाम् अधिकारिणां 75क्रमिके दीक्षांत संचलने मुख्यातिथित्वेन भवेत् सम्मिलितः। अमित शाह विधानसभा निर्वाचनानि आलक्ष्य सूर्यापेट जनपदे जनसभाम् अपि संबोधयेत्। इस्राएल हमास समूहयोः मिथः संघर्षस्य अद्य 21 दिनं। गाजा इत्यत्र सहायता सामग्र्यै यूरोपीय संघस्य आवाहनम्। उक्तं पीडितान् यावत् आवश्यक सामग्रीं प्रापयितुं भवेत् संघर्षविरामः। एशियन पैरा गेम्स इत्यत्र भारतीय क्रीडकानां प्रवर्तमानं भद्रं प्रदर्शनम्। अद्य यावत् श्रेष्ठ प्रदर्शनकर्तुः भारतीय दलस्य दृष्टिः पदकदृष्ट्या शतसंख्याम् अतिक्रान्तुम्। अद्य यावत् लक्ष्यवेध एथलेटिक्स बैडमिंटन इत्येतासु स्पर्धासु पदकार्जनस्य आशा। सप्तत्रिंशत्तम राष्ट्रियक्रीडानां गोवा राज्ये शुभारम्भः। अद्य वेटलिफ्टिंग, फेंसिंग, जिम्नास्टिक, नेटबॉल, मलखम्ब, रग्बी इत्येतासां स्पर्धानां भवेत् आयोजनम्। आईसीसी विश्व चषक प्रतियोगितायाम् अद्य दक्षिणाफ्रीकादलं सम्मुखीकुर्यात् पाकिस्तानदलम्। अफ्रीकादलं तावत् विजयक्रमम् अनुसर्तुं प्रयतेत। तत्रैव उपान्त्यचक्रे सहभागितां कर्तुं पाकिस्तानदलाय जयः अनिवार्यः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। एशिया महाद्वीपस्य सर्वतः बृहतः दूरसञ्चार जनसञ्चार माध्यम प्रौद्योगिकी मञ्चस्य इंडियन मोबाइल कांग्रेस इत्यस्य अद्य प्रधानमंत्री नरेंद्र मोदी उद्घाटनं कुर्यात्। अक्टोबर मासस्य 29 दिनाङ्कं यावत् दिल्ल्याम् आयोज्यमाने एतस्मिन् कार्यक्रमे दूरसञ्चार प्रौद्योगिकी क्षेत्रयोः भारतस्य अविश्वसनीय प्रगतिं सकलमपि जगत् साक्षात् करिष्यति। ग्लोबल डिजिटल इनोवेशन इत्येतेन विषयवस्तुना सह ऐषमः IMC इत्यस्य लक्ष्यम् उन्नतप्रविधीनां विकासक-निर्मातृ-निर्यातकरूपेण भारतस्थितेः सुदृढीकरणमस्ति। प्रधानमंत्री मोदी देशस्य 100 शैक्षणिकसंस्थानेभ्यः शतसंख्याकानां 5G यूज केस लैब्स इत्येतेषां समारम्भं कुर्यात्। अत्र 22 देशानां 1 लक्षसंख्याकानां प्रतिभागिनाम् उपस्थितेः संभावना अस्ति। प्रधानमंत्री नरेंद्र मोदी अद्य मध्यप्रदेशस्य चित्रकूटस्थलं प्रति समागतं स्यात्। प्रधानमंत्री द्विप्रहरं यावत् तत्र चित्रकूटम् आगच्छेत्। तत्र असौ सर्वतः प्रथमं रघुवीर मन्दिरे पूजार्चनं विदध्यात्। संत रणछोड़दास इत्यस्य समाधिस्थलं सम्प्राप्य पुष्पाञ्जलिम् अपि अर्पयेत्। सहैव परिसरस्थितस्य संस्कृतविद्यालयस्य अवलोकनम् अथ तत्रत्य व्यवस्थादिकम् अपि निरीक्षेत। एतत् सर्वम् अतिरिच्य प्रधानमंत्री नरेंद्र मोदी जगद्गुरु रामभद्राचार्यम् अपि तुलसी पीठन्यासे सम्मिलेत्। अथ तद्विलिखितानां संस्कृतपुस्तकानां विमोचनम् अपि कुर्यात्। ध्यातव्यमस्ति यत् जगद्गुरु रामभद्राचार्यः 10,000 पृष्ठसंयुतं पुस्तकम् एकं प्रणीतवान्, यत् ब्रेल लिप्यां लिखितं गतम् अस्ति।
एतस्य अपि विमोचनं प्रधानमन्त्री अद्य एव कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी ह्यः महाराष्ट्रस्य शिरडीस्थलं सम्प्राप्य श्री साईबाबा समाधिमन्दिरं सम्प्राप्तवान्। प्रधानमन्त्रिणा तत्र मन्त्रोच्चारपुरस्सरं विशेषपूजानुष्ठानं सम्पादितम्। शिरडीस्थलीये साईमन्दिरे प्रतिदिनं बृहत्संख्यायां श्रद्धालवः दर्शनार्थम् आयान्ति। मन्दिरम् एतत् जनेभ्यः पवित्रम् आस्थाकेन्द्रम् इति मन्यते। एतस्य मन्दिरस्य प्रसिद्धिः न केवलं देशे प्रत्युत विदेशेषु अपि अस्ति। तावत् मन्दिरपरिसरे प्रधानमन्त्रिणः पूजनावधौ अनेके गणमान्याः जनाः तत्र उपस्थिताः दृष्टिङ्गताः। प्रधानमन्त्री मोदी ह्यः तत्र महाराष्ट्रयात्राक्रमे निलवण्डे जलबन्धं सम्प्राप्य तत्र जलपूजनं विहितवान्। प्रधानमन्त्रिणा जलबन्धसम्पृक्ता प्रणालव्यवस्था अपि राष्ट्राय अभ्यर्पिता। एतेन जलबन्धस्य प्रणालविशेषस्य 7 प्रखण्डानां 82,100 ग्रामाः लाभान्विताः भविष्यन्ति। निलवण्डे जलबन्धसम्पृक्तस्य यस्य प्रणालस्य समारम्भं प्रधानमन्त्री कृतवान् तस्य परिणामः 85 किलोमीटर मितः अस्ति। प्रणालविशेषेण 7 प्रखण्डेभ्यः येभ्यः लाभः प्रापयिष्यते तेषु अहमदनगरजनपदस्य 6 प्रखण्डाः, नासिकजनपदस्य 1 प्रखण्डः च सम्मिलिताः सन्ति। निलवण्डे जलबन्धः एषः वस्तुतः 77,100 कोटिरूप्यकैः विकास्यमानः अस्ति। अत्रावसरे प्रधानमन्त्री जलबन्धसम्पृक्तायाः प्रदर्शिन्याः अपि अवलोकनं कृतवान्। तेन तत्र पादपारोपणम् अपि विहितम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गतदिने बेङ्गलूरुस्थितायाम् IIM इति संस्थायां स्वर्णजयन्ती समारोहावसरे स्थापनासप्ताहम् उद्घाटितवती। कार्यक्रमे सा उक्तवती यत् देशे अनया संस्थया अन्तर्जालीयशिक्षाक्षेत्रे छात्रेभ्यः महान् सहयोगः कृतः। राष्ट्रपतिः अकथयत् भारतं विश्वस्य सर्वतः बृहत् लोकतान्त्रिकं राष्ट्रमस्ति। एतस्य च सर्वविधविकासाय IIM बेङ्गलूरु इति संस्थायाः प्रविधिपरा महती भूमिका अस्ति इति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य तेलङ्गानाराज्यस्य राजधान्यां हैदराबादनगरे सरदार वल्लभभाई पटेल राष्ट्रियारक्षाकादम्यां भारतीयारक्षिसेवासम्बद्धानां परिवीक्षाधीनाधिकारिणां 75क्रमिके दीक्षान्तसञ्चलने मुख्यातिथित्वेन सम्मिलितः स्यात्। अत्रत्ये दीक्षान्तसञ्चलने 55 प्रशिक्ष्वाधिकारिणः अथ 20 वैदेशिकाधिकारिणः उपस्थिताः भवेयुः। एतस्मात् कार्यक्रमात् पश्चात् अमित शाहः प्रदेशस्य सूर्यापेट जनपदे निर्वाचनपरां जनसभाम् अपि एकां सम्बोधयेत्। विश्वे आर्थिकसमाह्वानानि सम्मुखीकर्तुं विदेशमन्त्री डॉ एस जयशंकरः शंघाई सहयोग संघटनस्य सदस्यदेशानां मिथः परस्परं सहयोगावश्यकतां सबलं प्रतिपादितवान्। किर्गिस्तानदेशस्य बिश्केक इत्यत्र शंघाई सहयोग संघटन सम्मेलनस्य उद्घाटनसमारोहे भारतस्य विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् विश्वम् आर्थिकसङ्कटस्य, नष्टायाः आपूर्तिशृङ्खलायाः, खाद्योर्जाक्षेत्रे असुरक्षायाः समाह्वानानि सम्मुखीकुर्वदस्ति। एतानि च समाह्वानानि सम्मुखीकर्तुं शंघाई सहयोग संघटनस्य सदस्यदेशानां परस्परं सहयोगः अत्यावश्यकः अस्ति इति। राष्ट्रीय स्वयंसेवक संघस्य सह सरकार्यवाह इति पदेन विभूषितस्य डॉ मनमोहन वैद्यस्य वी एंड द वर्ल्ड अराउंड इत्यस्य पुस्तकस्य लोकार्पणं ह्यः दिल्ल्याम् आयोजिते एकस्मिन् कार्यक्रमे अभवत्। कार्यक्रमस्य अध्यक्षतां भाजपादलस्य वरिष्ठः नेता डॉ मुरली मनोहरः जोशी अथ स्वामी अवधेशानन्दगिरिः च अकुरुताम्। कार्यक्रमे डॉ वैद्यः संसूचितवान् यत् एषः ग्रन्थः मम विभिन्नानां लेखानां संग्रहः अस्ति इति। मुझे लेखक किसने बनाया? एक घटना ने बनाया। इस पुस्तक में 34 आर्टिकल्स है। उसमें से 29 आर्टिकल्स 2018, 19, 20, 21 के हैं। 9 2018 के केवल 7 महीने में लिखे हुए हैं।
उसके पहले केवल 2 आर्टिकल से जो ऑन डिमांड लिखे गए थे। भाजपादलस्य वरिष्ठः नेता डॉक्टर मुरली मनोहरः जोशी तत्र ग्रन्थलेखकाय प्रकाशकाय च शुभकामनाः प्रकटितवान्। अथ उक्तवान् यत् अद्यत्वे एतादृशानां ग्रन्थानां लेखकानां च महती आवश्यकता अस्ति। पहला शब्द है वी और एंड द वर्ल्ड। वी नाम की पुस्तक, उसका एक अलग महत्व है और इसलिए मैं ऐसा समझता हूँ कि इस पुस्तक को समझने के लिए थोड़ा उस वी नाम की पुस्तक को भी ध्यान में रखना चाहिए। बहुत उसके ऊपर आलोचना हुई है, बहुत विरोध किया गया है, बहुत गालियां भी दी गई हैं, लेकिन वो गंभीरता से उस पर विचार किया जाए, उसके लिए ये पुस्तक आपको प्रेरित करती है। एशियन पैरा गेम्स इत्यत्र भारतीय क्रीडकानां प्रवर्तमानं भद्रं प्रदर्शनम्। अद्य श्रेष्ठ प्रदर्शनकर्तुः भारतीय दलस्य दृष्टिः पदकदृष्ट्या शतसङ्ख्याम् अतिक्रान्तुं भवेत्। साम्प्रतं भारतं 82 पदकानि जितवत् अस्ति, यत्र 18 स्वर्णपदकानि सन्ति। अद्य तावत् लक्ष्यवेध, एथलेटिक्स्, बैडमिण्टन् इत्येतासु स्पर्धासु पदकार्जनस्य आशा अस्ति। सप्तत्रिंशत् संख्याक राष्ट्रीय क्रीडा आयोजनं गोवाराज्ये जायमानमस्ति। राष्ट्रीय क्रीडा आयोजने एतस्मिन् क्रमे बह्व्यः नूतनाः क्रीडाः अपि समाविष्टाः सन्ति। एतत् आयोजनं ह्यः प्रभृति नवम्बर् मासस्य 9 दिनाङ्कं यावत् आयोजिताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रीय क्रीडा आयोजनस्य एतस्य उद्घाटनं ह्यः कृतवान्। एतासु क्रीडासु आहत्य 10,000 क्रीडकाः भागं गृह्णन्ति। अद्य एतस्य आयोजनस्य द्वितीये दिने वेट्लिफ्टिंग, फेंसिंग, जिम्नास्टिक्स, नेटबॉल, मलखम्ब, रग्बी इत्येतासां स्पर्धानाम् आयोजनं भवेत्। आईसीसी विश्वचषक प्रतियोगितायाम् अद्य दक्षिणाफ्रीकादलं पाकिस्तानदलं सम्मुखीकुर्यात्। दक्षिणाफ्रीकादलं तावत् विजयक्रमम् अनुसर्तुं प्रयतेत। तत्रैव उपान्त्यचक्रे सहभागितां कर्तुं पाकिस्तानदलाय जयः अनिवार्यः अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।